दत्तात्रेयं महात्मानं वरदं भक्तवत्सलं प्रपन्नार्तिहरं वन्दे स्मर्तृगामी सनोवतु दीनबन्धुं कृपा सिन्धुं सर्वकारणकारणं सर्वरक्षाकरं वन्दे स्मर्तृगामी सनोवतु शरणागतदीनार्ता परित्राणपरायणम् नारायणं विभुं वन्दे स्मर्तृगामी सनोवतु सर्वानर्दहरं देवं सर्वमङ्गलमङ्गलम् सर्वक्लेशहरं वन्दे स्मर्तृगामी सनोवतु ब्रह्मण्यं धर्मतत्त्वज्ञं भक्तकीर्तिविवर्धनं भक्ताभीष्टप्रदं वन्दे स्मर्तृगामी सनोवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः तापप्रशमनं वन्दे स्मर्तृगामी सनोवतु सर्वरोगप्रशमनं सर्वपीडानिवारणं विपदुद्धरणं वन्दे स्मर्तृगामी सनोवतु जन्मसंसारबन्धग्नम् स्वरूपानन्ददायकम् निःश्रेयसपदम् वन्दे स्मर्तृगामी स नोऽवतु जयलाभयसः कामः दातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमम् प्रपठे सुकृती भवेत् दत्तात्रेयम् महात्मानम् वरदम् भक्तवत्सलम् प्रपन्नार्तिहरं वन्दे स्मर्तृगामी सनोवतु दीनबन्धुं कृपासिन्धुं सर्वकारणकारणम् सर्वरक्षाकरं वन्दे स्मर्तृगामी सनोवतु शरणागत दीनार्ता परित्राणपरायणम् नारायणं विभुं वन्दे स्मर्तृगामी सनोवतु सर्वानर्दहरं देवं सर्वमङ्गलमङ्गलम् सर्वक्लेशहरं वन्दे स्मर्तृगामी सनोवतु ब्रह्मण्यम् धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनं भक्ताभीष्टप्रदम् वन्दे स्मर्तृगामी सनोवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः तापप्रशमनं वन्दे स्मर्तृगामी सनोवतु सर्वरोगप्रशमनं सर्वपीडानिवारणम् विपदुद्धरणं वन्दे स्मर्तृगामी सनोवतु जन्मसंसारबन्धज्ञम् स्वरूपानन्ददायकम् निःश्रेयसपदं वन्दे स्मर्तृगामी सनोवतु जयलाभयसः कामः दातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमम् प्रपठेत् सुकृति भवेत् दत्तात्रेयम् महात्मानम् वरदम् भक्तवत्सलम् प्रपन्नार्तिहरम् वन्दे स्मर्तृगामी सनोवतु दीनबन्धुं कृपा सर्वकारणकारणम् सर्वकारणकारणं सर्वरक्षाकरं वन्दे स्मर्तृगामी सनोवतु शरणागत शरणागतदीनार्ता परित्राणपरायणम् नारायणं विभुं वन्दे स्मर्तृगामी सनोवतु सर्वानर्दहरं देवम् सर्वमङ्गलमङ्गलम् सर्वक्लेशहरम् वन्दे स्मर्तृगामी सनोवतु ब्रह्मण्यम् धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदम् वन्दे स्मर्तृगामी सनोवतु शोषणम् पापपङ्कस्य दीपनम् ज्ञानतेजसः पप्रशमनं वन्दे स्मर्तृगामी सनोवतु सर्वरोगप्रशमनम् सर्वपीडानिवारणम् विपदुद्धरणं वन्दे स्मर्तृगामी सनोवतु जन्मसंसारबन्धज्ञम् स्वरूपानन्ददायकम् निःश्रेयसपदं वन्दे स्मर्तृगामी सनोवतु जयलाभयसः कामः दातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमम् प्रपठे सुकृती भवेत् दत्तात्रेयम् महात्मानम् वरदम् भक्तवत्सलम् प्रपन्नार्तिहरं वन्दे स्मर्तृगामी सनोवतु। नोऽवतु दीनबन्धुम् सर्वकारणकारणम् सर्वरक्षाकरम् वन्दे स्मर्तृगामी सनोवतु शरणागतवीनार्ता परित्राणपरायणम् नारायणम् विभुम् वन्दे स्मर्तृगामी सनोवतु सर्वानर्दहरम् देवम् सर्वमङ्गलमङ्गलम् सर्वक्लेशहरम् वन्दे स्मर्तृगामी सनोवतु ब्रह्मण्यं धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदं वन्दे स्मर्तृगामी सनोवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः तापप्रशमनं वन्दे स्मर्तृगामी सनोवतु सर्वरोगप्रशमनम् सर्वपीडानिवारणम् विपदुद्धरणं वन्दे स्मर्तृगामी सनोवतु जन्मसंसारबन्धग्नम् स्वरूपानन्ददायकम् निःश्रेयसपदं वन्दे स्मर्तृगामी सनोवतु जयलाभयसः कामः धातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमम् पठेत् सुकृती भवेत् दत्तात्रेयम् महात्मानम् वरदम् भक्तवत्सलम् प्रपन्नार्तिहरम् वन्दे स्मर्तृगामी सनोवतु दीनबन्धुम् कृपा सिन्धुम् सर्वकारणकारणम् सर्वरक्षाकरम् वन्दे स्मर्तृगामी सनोवतु शरणागतदीनार्ता परित्राणपरायणम् नारायणं विभुं वन्दे स्मर्तृगामी सनोवतु सर्वानर्दहरं देवं सर्वमङ्गलमङ्गलम् सर्वक्लेशहरं वन्दे स्मर्तृगामी सनोवतु ब्रह्मण्यं धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदं वन्दे स्मर्तृगामी सनोवतु शोषणम् पापपङ्कस्य दीपनम् ज्ञानतेजसः तापप्रशमनं वन्दे स्मर्तृगामी सनोवतु सर्वरोगप्रशमनम् सर्वपीडानिवारणम् विपदुद्धरणं वन्दे स्मर्तृगामी सनोवतु जन्मसंसारबन्धग्नम् स्वरूपानन्ददायकं निःश्रेयसपदं वन्दे स्मर्तृगामी सनोवतु जयलाभयसः कामः धातुर्दत्तस्य यस्तवं भोगमोक्षप्रदस्येमं प्रपठेत् सुकृति भवेत् दत्तात्रेयं महात्मानं वरदं भक्तवत्सलम् प्रपन्नार्तिहरं वन्दे स्मर्तृगामी सनोवतु दीनबन्धुं कृपा सिन्धुं सर्वकारणकारणं सर्वरक्षाकरं वन्दे स्मर्तृगामी सनोवतु शरणागतदीनार्ता परित्राणपरायणम् नारायणम् विभुं वन्दे स्मर्तृगामी सनोवतु सर्वानर्दहरम् देवम् सर्वमङ्गलमङ्गलम् सर्वक्लेशहरम् वन्दे स्मर्तृगामी सनोवतु ब्रह्मण्यम् धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदम् वन्दे स्मर्तृगामी सनोवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः तापप्रशमनं वन्दे स्मर्तृगामी सनोवतु सर्वरोगप्रशमनं सर्वपीडानिवारणं विपदुद्धरणं वन्दे स्मर्तृगामी सनोवतु जन्मसंसारबन्धग्नम् स्वरूपानन्ददायकम् निःश्रेयसपदम् वन्दे स्मर्तृगामी स नोऽवतु जयलाभयसः कामः दातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमम् प्रपठेत् सुकृति भवेत् दत्तात्रेयम् महात्मानम् वरदम् भक्तवत्सलम् प्रपन्नार्तिहरं वन्दे स्मर्तृगामी सनोवतु दीनबन्धुं कृपासिन्धुं सर्वकारणकारणम् सर्वरक्षाकरं वन्दे स्मर्तृगामी सनोवतु शरणागत दीनार्ता परित्राणपरायणम् नारायणं विभुं वन्दे स्मर्तृगामी सनोवतु सर्वानर्दहरं देवं सर्वमङ्गलमङ्गलम् सर्वक्लेशहरं वन्दे स्मर्तृगामी सनोवतु ब्रह्मण्यम् धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदम् वन्दे स्मर्तृगामी सनोवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः तापप्रशमनं वन्दे स्मर्तृगामी सनोवतु सर्वरोगप्रशमनं सर्वपीडानिवारणम् विपदुद्धरणं वन्दे स्मर्तृगामी सनोवतु जन्मसंसारबन्धज्ञम् स्वरूपानन्ददायकम् निःश्रेयसपदं वन्दे स्मर्तृगामी सनोवतु जयलाभयसः कामः दातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमम् प्रपठे सुकृति भवेत् दत्तात्रेयम् महात्मानम् वरदम् भक्तवत्सलम् प्रपन्नार्तिहरम् वन्दे स्मर्तृगामी सनोवतु दीनबन्धुं कृपासिन्धुं सर्वकारणकारणम् सर्वरक्षाकरं वन्दे स्मर्तृगामी सनोवतु शरणागत शरणागतदीनार्ता परित्राणपरायणम् नारायणं विभुं वन्दे स्मर्तृगामी सनोवतु सर्वानर्दहरं देवं सर्वमङ्गलमङ्गलम् सर्वक्लेशहरं वन्दे स्मर्तृगामी सनोवतु ब्रह्मण्यम् धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदम् वन्दे स्मर्तृगामी सनोवतु शोषणम् पापपङ्कस्य दीपनम् ज्ञानतेजसः तापप्रशमनम् वन्दे स्मर्तृगामी सनोवतु सर्वरोगप्रशमनं सर्वपीडानिवारणम् विपदुद्धरणं वन्दे स्मर्तृगामी सनोवतु जन्मसंसारबन्धग्नम् स्वरूपानन्ददायकं निःश्रेयसपदं वन्दे स्मर्तृगामी सनोवतु जयलाभयशः कामः दातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमम् प्रपठे सुकृती भवेत् दत्तात्रेयम् महात्मानम् वरदम् भक्तवत्सलम् प्रपन्नार्तिहरम् वन्दे स्मर्तृगामी स नोऽवतु दीनबन्धुम् कृपा सर्वकारणकारणम् सर्वरक्षाकरं वन्दे स्मर्तृगामी सनोवतु परित्राण परित्राणपरायणम् नारायणं विभुं वन्दे स्मर्तृगामी सनोवतु सर्वानर्दहरं देवं सर्वमङ्गलमङ्गलम् सर्वक्लेशहरं वन्दे स्मर्तृगामी सनोवतु ब्रह्मण्यं धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदं वन्दे स्मर्तृगामी सनोवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः तापप्रशमनं वन्दे स्मर्तृगामी सनोवतु सर्वरोगप्रशमनम् सर्वपीडानिवारणम् विपदुद्धरणं वन्दे स्मर्तृगामी स्मर्तृगामीसनोवतु जन्मसंसारबन्धज्ञम् स्वरूपानन्ददायकम् निःश्रेयसपदम् वन्दे स्मर्तृगामीसनोवतु जयलाभयशः कामः दातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमम् पठेत् सुकृती भवेत् दत्तात्रेयम् महात्मानम् वरदम् भक्तवत्सलम् प्रपन्नार्तिहरम् वन्दे स्मर्तृगामी सनोवतु दीनबन्धुम् कृपा सिन्धुम् सर्वकारणकारणम् सर्वरक्षाकरम् वन्दे स्मर्तृगामी सनोवतु शरणागत दीनार्ता परित्राणपरायणम् नारायणं विभुं वन्दे स्मर्तृगामी सनोवतु सर्वानर्दहरं देवं सर्वमङ्गलमङ्गलम् सर्वक्लेशहरं वन्दे स्मर्तृगामी सनोवतु ब्रह्मण्यं धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदं वन्दे स्मर्तृगामी सनोवतु शोषणम् पापपङ्कस्य दीपनम् ज्ञानतेजसः तापप्रशमनं वन्दे स्मर्तृगामी सनोवतु सर्वरोगप्रशमनम् सर्वपीडानिवारणम् विपदुद्धरणं वन्दे स्मर्तृगामी सनोवतु जन्मसंसारबन्धग्नम् स्वरूपानन्ददायकं निःश्रेयसपदं वन्दे स्मर्तृगामी सनोवतु जयलाभयसः कामः धातुर्दत्तस्य यस्तवं भोगमोक्षप्रदस्येमं प्रपठेत् सुकृति भवेत् दत्तात्रेयं महात्मानं वरदं भक्तवत्सलम् प्रपन्नार्तिहरं वन्दे स्मर्तृगामी सनोवतु दीनबन्धुं कृपा सिन्धुं सर्वकारणकारणं सर्वरक्षाकरं वन्दे स्मर्तृगामी सनोवतु शरणागतदीनार्ता परित्राणपरायणम् नारायणम् विभुं वन्दे स्मर्तृगामी सनोवतु सर्वानर्दहरम् देवम् सर्वमङ्गलमङ्गलम् सर्वक्लेशहरम् वन्दे स्मर्तृगामी सनोवतु ब्रह्मण्यम् धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदम् वन्दे स्मर्तृगामी सनोवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः तापप्रशमनं वन्दे स्मर्तृगामी सनोवतु सर्वरोगप्रशमनं सर्वपीडानिवारणं विपदुद्धरणं वन्दे स्मर्तृगामी सनोवतु जन्मसंसारबन्धग्नम् स्वरूपानन्ददायकम् निःश्रेयसपदं वन्दे स्मर्तृगामी स नोऽवतु जयलाभयसः कामः यस्तवम् भोगमोक्षप्रदस्येमं प्रपठेत् सुकृती भवेत्